रुद्राय पशुपतये कर्णाजन्म अवलिप्ता रौद्र नमो रूपाः पर्जन्याः। श्रियं देवी मुपव्वये श्रीर्मा देवी जुषदाम् स्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्। ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो ममाहमजानि गर्भधामा त्वमजासि गर्भधामा। ॐ अम्बे अम्बिके मालिके नमानयति कश्चन शासति स्वाकाः सुभद्रिकां काम्बीलवासिनीं मा। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यविन्देयं कामस्त्वं पुरुषानहम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्त्वं पुरुषानहम्। ॐ अस्य पूर्वामृतमध्याम् अद्भ्यः संवृताः पृथिव्यैरासाश्च विश्वकर्मणः क्षमावर्ताताग्रे भूतस्या जाताः पातिरेक आसीत सदाधारा पृथिवीं द्यामुतेम कस्मै देवायाः विखा विधिम। ॐ जन्नेन जिज्ञामाया जन्ता देवा तानि धर्माणि प्रथमान्य जन्नाते हानकं महिमानः सजन्ता जतरा पूर्वे साध्याः सन्ति। हरि ओम सहस्रशीर्षा